सुश्रुत कला शारीर सुश्रुत शारीर स्थान अध्याय 4 श्लोक 5 ते 24 कला खल्वपि सप्त संभवन्ति धात्वा शयांतर मर्यादा भवतश्चात्र यथा हि सारः कोष्ठेषु छिद्यमानेषु दृश्यते तथा धातुर्हि मांसेषु छिद्यमानेषु दृश्यते स्नायुभिश्च प्रतिच्छन्नान् सन्ततांश्च जरायुणा श्लेष्मणावेष्टितांश्चापि कलाभागास्तु तान् विदुः तासां प्रथमा मांसधरा नाम यस्यां मांसशिरास्नायु धमनी स्रोतसां प्रताना भवन्ति यथा विसमृणालानि विवर्धन्ते समन्ततः भूमौ पङ्कोदकस्थानि तथा मांसे शिरादयः द्वितीया रक्तधरा नाम मांसस्य अभ्यन्तरतः तस्यां शोणितं विशेषतश्च शिरासु यकृत्पिलिन्नोश्च भवति वृक्षाद् यथा अभिप्रहतात् क्षीरेण क्षीरमावहेत् मांसादेवं क्षतात् क्षिप्रं शोणितं सम्प्रसिच्यते तृतीया मेदोधरा नाम मेदो हि सर्वभूतानाम् उदरस्थम् अन्वस्थिषु च महत्सु च मज्जा भवति चात्र स्थूलास्थीषु विशेषेण मज्जात्वभ्यन्तराश्रितः अथेतरेषु सर्वेषु सरक्तं मेद उच्यते शुद्धमांसस्य यस्नेहः सा वसा परिकीर्तिता चतुर्थी श्लेष्मधरा नाम सर्वसन्धिषु प्राणभृता भवन्ति स्नेहाभ्यक्ते यथा यक्षे चक्रं साधु प्रवर्तते सन्धयः साधु वर्तन्ते संश्लिष्टा श्लेष्मणा तथा पंचमी पुरुषधरा नाम या अंतःकोष्ठे मलम् अभिविभजते पक्वाशयस्था यकृत्समन्तात् कोष्ठं च तथान्त्राणि समाश्रिता उण्डुकस्थं विभजते मलं मलधरा कला षष्ठी पित्तधरा नाम या चतुर्विधम् अन्नं पान षष्ठी पित्तधरा नाम या चतुर्विधम् अन्नपानम् उपयुक्तम् आमाशयत् प्रच्युतं पक्वाशयोपस्थं धारयति अशितं खादितं पीतं दीढं कोष्ठगतं नृणां तज्जीर्यति यथा कालं शोषितं पित्ततेजसा सप्तमी शुक्रधरा नाम या सर्व प्राणिनां सर्व शरीरव्यापिनी यथा पयसि सर्पिस्तु गूढश्चेक्षौरसौ यथा शरीरेषु तथा शुक्रं नृणान् विद्याद्भिषग्वरः द्व्यङ्गुले दक्षिणे पार्श्वे बस्तिद्वारस्य चाप्यधः मूत्रस्रोतपयात् शुक्रं पुरुषस्य प्रवर्तते कृत्स्नदेहाश्रितं शुक्रं प्रसन्नमनसस्तथा स्त्रीषु व्यवायतश्चापि हर्षात् तत्सम्प्रवर्तते गृहीतगर्भाणाम् आर्तववहानां स्रोतसां वर्त्मानि अवरुध्यते गर्भेण तस्मात् गृहीतगर्भाणाम् आर्तवं न दृश्यते ततस्तद् अधः प्रातहतम् ऊर्ध्वम् आगतम् अपरं च उपचीयमानम् अपरा इति अभिधीयते शेषं च ऊर्ध्वतरम् आगतं पयोधरौ अभिविप्रतिपद्यते तस्मात् गर्भिण्यः पीन उन्नत पयोधरा भवन्ति। हरि ओम।